भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्यत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पर्षेत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यागनिः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परो रजसे सावनो जातिवेदसे सुनवां सोममरातियोतो निदहाति वेदः स नः पश्येत हि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्याग्निः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्।